CIET NCERT द्वारा प्रस्तुतमस्ति सप्तम कक्षायाः संस्कृतध्वनि पाठ्यपुस्तकं दीपकम्। एकादशः पाठः पृष्ठसङ्ख्या 1500। द्वीपेषु रम्यः दीपो अण्डमानः। अत्र पृष्ठे एकं चित्रमस्ति। चित्रे सूर्यः उदेति। समुद्रस्य एतत् चित्रम्। अत्र जले मीनाः सन्ति। द्वे गोत्सकौ स्तः। तेषु मुखेषु श्वासनलिका वर्तते। एका शिक्षिका अस्ति, छात्रान् निर्दिशति। छात्राश्च औत्सुक्येन चित्रं पश्यन्ति। शिक्षिका वदति, छात्राः एतत् चित्रं पश्यन्तु, एतत् आकर्षकं खलु? बालकः वदति, आम् आचार्ये, बहु आकर्षकमस्ति। शिक्षिका वदति, एतत् स्थानं कुत्र अस्ति, भवन्तः जानन्ति किम्? छात्रा वदति, नैवाचार्ये। शिक्षिका कथयति, सावधानं पश्यन्तु, एतत् स्थानम् अस्माकं देशस्य कश्चन रमणीयः द्वीपः अस्ति। एतस्य विषये किञ्चित् अद्य जानीमः। पृष्ठसङ्ख्या 1600। पुनः एकं चित्रमस्ति। चित्रे शिक्षिका कक्षायां भारतस्य मानचित्रं दर्शयति। अत्र अण्डमानद्वीपसमूहस्य अपि बृहदाकारकं चित्रमस्ति। पृष्ठभागे कानिचन पुस्तकानि मञ्जूषायां सन्ति। अध्यापिका भारतस्य मानचित्रे अण्डमानद्वीपसमूहं दर्शयन्ति। एषः भारतस्य 8 केन्द्रशासितप्रदेशेषु अन्यतमः अण्डमानद्वीपसमूहः अस्ति। एतस्य राजधानी श्रीविजयपुरमस्ति। पूर्वम् आङ्ग्लशासनेन अस्य नाम पोर्ट ब्लेयर इति दत्तम् आसीत्। सर्वे उत्साहिताः बालाः। महोदये, वयम् एतस्य विषये किञ्चित् अधिकं ज्ञातुमिच्छामः। अध्यापिका अस्तु। भो सूर्यांश, भवान् किमपि वक्तुमिच्छति इति प्रतिभाति। सूर्यांशः सत्यं महोदये, ह्यः भवती एतस्य पाठस्य विषये सङ्केतं दत्तवती। तदा अहं गृहं गत्वा जालपुटे एतस्य अन्वेषणम् अकरवम्। अध्यापिका समीचीनं सूर्यांश, भवान् किम् अन्विष्टवान् तत्र? सूर्यांशः महोदये, रामायणकाले अस्य द्वीपस्य नाम हण्डुकमान् आसीत्। एषः शब्दः प्रायः हनुमान् इति शब्दस्य परिवर्तितं रूपम्। प्रथमशताब्द्याम् अस्य नाम अगादेमन् आसीत्। ततः परम् अङ्गादेमन् जातम् इति सर्वकारस्य आधिकारिकजालपुटे अहं दृष्टवान्। दीपेशः अहो, अस्य नाम्नः इतिहासः अद्भुतः अस्ति। किन्नु खलु भारतस्य इतिहासे अस्य द्वीपस्य काचित् विशिष्टा भूमिका अस्ति? अध्यापिका आम्, महती भूमिका अस्ति अस्य द्वीपस्य। पृष्ठसङ्ख्या 700। अत्र एकं चित्रमस्ति। सेल्युलर् कारागारस्य चित्रम् अत्र वर्णितमस्ति। अपरत्र कारागारे एकः स्वातन्त्र्यवीरः निबद्धमानः अस्ति। दीपा, कीदृशी भूमिका महोदये, कृपया सूचयतु। अध्यापिका अस्मिन् द्वीपे सेल्युलर् इति कारागारमस्ति। अस्य कारागारस्य अपरं नाम कालापानी इत्यपि अस्ति। सुधीरः साश्चर्यम्, आचार्ये, अस्य कः अभिप्रायः? सुरेखा कालापानी इति शब्दं श्रुत्वा एव भीतिः भवति। अध्यापिका सत्यमेव, भारतस्य स्वातन्त्र्यार्थं युद्धरतानां क्रान्तिकारिणां दमनार्थं ब्रिटिश् जनैः निर्मितं त्रितलात्मकम् एतत् कारागारम्। अत्रैव महान् देशभक्तः स्वातन्त्र्यवीरः सावरकरः मातृभूमेः रक्षणाय 10 वर्षाणि यावत्
कल्पनातीतं घोरं कष्टं सोढवान्। मुकुन्दः: अहो धन्याः ते स्वातन्त्र्यवीराः, तेषां बलिदानेन एव वयं सुखेन जीवामः। सूर्यांशः: आचार्ये, एतत् स्थानं यूनेस्को संस्थायाः वैश्विकसम्पदः सूच्यामपि संरक्षितम्। ऋचा: महोदय, किम् अस्मिन् द्वीपे जनाः अपि निवसन्ति? अध्यापिका: आम्, तत्र काश्चन अण्डमानी, ऊङ्गी, जारवा, सेण्टिनली इत्यादयः विशिष्टाः जनजातयः निवसन्ति। अण्डमानी, ऊङ्गी, जारवा जनजातीनाम् आजीविकायै सर्वकारः पृष्ठसङ्ख्या 1800 नारिकेलस्य उद्यानानां निर्माणम् अकरोत्। सेण्टिनली जनजातीयाः समाजात् दूरे तिष्ठन्ति, तेषां जनसङ्ख्यापि स्वल्पा एव। अत्र एकं चित्रं प्रदत्तमस्ति। चित्रे विशिष्टसमुदायस्य जनाः नृत्यं कुर्वन्ति। तत्र पुरुषः वाद्ययन्त्रं वादयन्ति, महिला च नृत्यं कुर्वन्ति। सुरुचिः: महोदय, अत्र भ्रमणाय विशिष्टानि स्थानानि कानि? अध्यापिका: भवत्सु कोऽपि अस्मिन् विषये कथयितुम् इच्छति? राजर्षिः: आम् महोदय, अहं वक्तुम् इच्छामि। अहम् एकदा पित्रा सह भ्रमणाय तत्र अगच्छम्। वयं तत्र सर्वत्र प्रकृतेः हारित्यं, नीलसमुद्रं च दृष्टवन्तः। वयं महात्मा गान्धी मरीन् राष्ट्रियम् उद्यानं, नॉर्थ बे द्वीपं, समुद्रिका नौसेना, समुद्रीयसङ्ग्रहालयं, कालापत्थर तटं, विजयनगरं तटं च दृष्टवन्तः। तत्र भारतस्य समुद्रतटेषु राधानगरतटस्य अत्यन्तं विशिष्टं स्थानमस्ति। तत्रत्यः श्वेतरेणुः, नीलं निर्मलं जलं, पारदर्शी समुद्रतलं च अविस्मरणीयमस्ति। अत्र अधोभागे एकं चित्रमस्ति समुद्रस्य। अत्र समुद्रे द्वौ बालकौ मस्तके रिपीट्। अत्र जले द्वौ बालकौ शिरे शिरस्त्राणं धारयन्तौ जले निमग्नौ स्तः। पृष्ठसङ्ख्या 1900। पुनः एकं चित्रमस्ति। चित्रे केचन जनाः समुद्रे विहरन्ति। तेषां शिरसि शिरस्त्राणं वर्तते, जले मीनाः सन्ति, मुखे च श्वासनलिकाः वर्तन्ते। अध्यापिका: उत्तमं राजर्षे, किं भवान् स्वराजद्वीपं दृष्टवान्? राजर्षिः: न स्मरामि महोदये। अध्यापिका: स्वराजद्वीपे एलिफेण्टा तटे, नॉर्थ बे अन्तरीपे च सिन्धुतलविहारं, स्कूबा डैविङ्ग्, स्नॉर्कलिङ्ग् इत्यादयः विविधाः गतिविधयः चलन्ति। समुद्रस्य अन्तर्भागः विविधवर्णैः मत्स्यैः, कच्छपैः, अन्यैः जलचरैः, प्रवालशृङ्खलाभिः च अलङ्कृतः इव दृश्यते। पृष्ठसङ्ख्या 20। छात्राः: महोदये, अण्डमानजनाः आजीविकार्थं किं कुर्वन्ति? अध्यापिका: तत्र मुक्तामालाः, शुक्तिशिल्पानि, नारिकेलशिल्पानि, उपस्कराः च इत्यादीनाम् उत्पादनेन, वाणिज्येन च तेषाम् आजीविका चलति। केचन कृषिकार्येण, मत्स्यव्यापारेण च जीविकां निर्वहन्ति। एतत् प्रदर्शनार्थम् अत्र एकं चित्रं प्रदत्तमस्ति। चित्रे केचन जनाः वस्तूनां क्रयणं कुर्वन्ति, अपराश्च वस्तूनि विक्रीणयन्ते। एका महिला मत्स्यान् विक्रीणोति, अपराश्च क्रीणन्ति। छात्राः: आचार्ये, अस्य वर्णनं श्रुत्वा, चित्राणि च दृष्ट्वा अस्माकं मनसि तत्र भ्रमणाय उत्सुकता जागरिता। अध्यापिका: अस्तु, वयम् अवश्यमेव तत्र शैक्षिकभ्रमणार्थं गमिष्यामः। अधुना वयं मिलित्वा गायामः। हुतात्मनां पूततपः स्थलीयं, विनायकादि स्तुतिभाजनानां,
स्वराष्ट्रधर्मं ननु शिक्षयन्ति सुदर्शनीया भुवि तीर्थकल्पा। पृष्ठ संख्या 1 वयं शब्दार्थान् जानीमः। शब्दः अर्थः हिंदी इंग्लिश मातृभाषया अर्थं लिखन्तु। द्वीपः अन्तरीपः टापू आइलैंड आकर्षकं रमणीयं मनोहर अट्रैक्टिव। जालपुटे अंतर्जाले वेबसाइट पर ऑन द वेबसाइट। अन्वेषणं संधानं खोज सर्च। स्वातंत्र्यार्थं स्वाधीनतार्थं स्वतंत्रता के लिए फॉर फ्रीडम। युद्धरतानां संघर्षरतानां लड़ाई में लगे हुए लोगों के। ऑफ द पीपल engrossed in battle। कल्पनातीतम विचारातीतम चिंतन से परे बियॉन्ड इमेजिनेशन। घोरम भीषणम भयानक टेरिफिक। वैश्विक संपदः विश्वन्यासस्य विश्व धरोहर का ऑफ वर्ल्ड हेरिटेज। सोढ़वान सहनम कृतवान सहन किया बोर। सूच्यां तालिकायां सूची में इन द लिस्ट। कारागारम बंधन गृहम कारागृह प्रिजन। त्रितलात्मकम त्रिस्तरीयम 3 तल का 3 स्टोरेड। 10 वर्षं यावत् पर्यन्तं तक अंटिल। जनजाति गणजाति वनवासी ट्राइबल। श्वेतरेणुः धवलधूलिः श्वेतबालू वाइट सैंड। पारदर्शी तलदर्शी आर पार दिखने वाला ट्रांसपेरेंट। हारित्यम हारितस्य भावः हरियाली को ग्रीनरी। मुक्तामालाः मौक्तिक मालाः मोतियों की मालाओं को पर्ल नेकलेस। नारिकेलम श्रीफलम नारियल कोकोनट। उपस्कराः वेसवाराः मसाले सीजनिंग। शिल्पानि चित्रकलादिकर्माणि शिल्पकला स्कल्पचर। कच्छपः कूर्मः कछुआ टर्टॉइज। प्रवालप्रस्तरैः विद्रुमशिलाभिः मूंगे की चट्टानों से बाय द कोरल रीफ्स। पृष्ठ संख्या 22। वयम् अभ्यासं कुर्मः। प्रश्न संख्या 1। पाठं पठित्वा अधोलिखितानि पदानि परस्परं मेलयन्तु। अत्र उत्तरं प्रदत्तम् अस्ति। क इति तालिकायां लिखितमस्ति हान्दुमान्। ख इति तालिकायाम् अण्डमानः इत्यनेन सह अस्य मेलनं कृतम् अस्ति। एवं प्रकारेण क तालिकायां लिखितानि पदानि सन्ति तेषां मेलनं रिपीट ख भागे लिखितेन पदेन सह करणीयमस्ति। कालापानी जारवा स्वराजद्वीपः राधानगरतटः स्वातन्त्र्यवीरः। ख तालिकायां एलिफेंटा श्वेतरेणुः सावरकरः सेल्युलर कारागारः जनजातिः। प्रश्न संख्या 2। अधोलिखितानां प्रश्नानाम् उत्तराणि पूर्णवाक्येन लिखन्तु। क रामायणकाले अंडमान द्वीपस्य नाम किम् आसीत्? ख स्वातन्त्र्यवीरः सावरकरः कति वर्षाणि कष्टं सोढवान्? ग अंडमान द्वीपे काः जनजातयः निवसन्ति? घ अंडमान द्वीपे आजीविकार्थं जनाः किं कुर्वन्ति? ङ अन्ते सर्वे मिलित्वा कं श्लोकं गायन्ति? प्रश्नानुसारं लिखन्तु। अत्र एकं चित्रं प्रदत्तमस्ति। अत्र एकः स्वातन्त्र्यवीरः कारागारे निबद्धः अस्ति। प्रश्न संख्या 3। पाठं दृष्ट्वा रिक्तस्थानानि पूरयन्तु। क अंडमान द्वीपस्य राजधानी रिक्तस्थानम् अस्ति। ख सूर्यांशः गृहं गत्वा
रिक्तस्थानम् अण्डमानस्य अन्वेषणम् अकरोत्। ग प्रथमशताब्द्याम् अस्य नाम रिक्तस्थानम् इति आसीत्। घ अस्मिन् द्वीपे रिक्तस्थानम् इति कारागारम् अस्ति। ङ वयं स्वातन्त्र्यवीराणां रिक्तस्थानं सुखेन जीवामः। च कालापानी रिक्तस्थानं संस्थायाः वैश्विकसम्पदः सूच्यां संरक्षितम्। छ कृषिकार्येण रिक्तस्थानं च जीविकां निर्वहन्ति। रिक्तस्थानेषु उत्तरं लिखन्तु। पृष्ठसङ्ख्या 23 प्रश्नसङ्ख्या 4 अधोलिखितानां विशेषणविशेष्यपदानां मेलनं कृत्वा रिक्तस्थानानि पूरयन्तु। क नीलं समुद्रतटेषु। अग्रे उदाहरणं प्रदत्तमस्ति। नीलं समुद्रं। ख सुन्दरतमेषु आपणे। ग स्वीयाः समुद्रं। घ विविधवर्णाः रीतिपरम्पराः। ङ स्थानीये स्थानं। च प्रथमं मत्स्याः। अत्र वर्णाः क्रमानुसारेण न सन्ति। रिपीट् उचितपदस्य उचितपदेन सह मेलनं कृत्वा रिक्तस्थानेषु उत्तराणि लिखन्तु। प्रश्नसङ्ख्या 5 समुचितानि पदानि चित्वा विशेषणानुसारं विशेष्यपदं लिखन्तु। मञ्जूषा प्रदत्ता अस्ति। अत्र पदानि सन्ति यथा वृक्षान्, गुरुकुलं, गृहे, तटस्य, पाठशालां, पुस्तकानि, शाटिकायां, गजाय, युवती, मार्गः। प्रश्नः क नूतने रिक्तस्थानं। ख पवित्रं रिक्तस्थानं। ग रक्तायां रिक्तस्थानं। घ उत्तमानि रिक्तस्थानं। ङ सुदीर्घ रिक्तस्थानं। च सुन्दरी रिक्तस्थानं। छ उन्नतान् रिक्तस्थानं। ज विशालां रिक्तस्थानं। झ स्थूलाय रिक्तस्थानं। य तस्य रिक्तस्थानं। प्रश्नसङ्ख्या 6 पट्टिकातः सर्वनामविशेषणपदानि चित्वा वाक्यानि पूरयन्तु। अत्र अधोभागे एका मञ्जूषा प्रदत्ता अस्ति। पदानि लिखितानि सन्ति यथा ते, तस्मिन्, तत्, तेषां, एषा, तौ, तस्यै, ताः, तेन, सः। चित्रमस्ति। चित्रे केचन बालकाः जलं पिबन्ति। प्रश्नः क रिक्तस्थानं पुष्पाणाम् उद्यानम् अस्ति। ख रिक्तस्थानं वृद्धा आपणं गच्छति। ग रिक्तस्थानं चित्रे चन्द्रयानम् अस्ति। घ रिक्तस्थानं शिक्षकः संस्कृतं पाठयति। ङ रिक्तस्थानं बालकाः जलं पिबन्ति। पृष्ठसङ्ख्या 24 चित्रमस्ति। द्वौ मयूरः स्तः। मयूरो नृत्यतः। च रिक्तस्थानं पुष्पम् आकर्षकम् अस्ति। छ रिक्तस्थानं कन्दुकेन क्रीडन्ति। ज रिक्तस्थानं शिक्षिकाः गीतं शिक्षयन्ति। झ रिक्तस्थानं मयूरौ नृत्यतः। ञ रिक्तस्थानं बालिकायै पुस्तकानि यच्छ। अत्र रिक्तस्थानेषु मञ्जूषातः पदं चित्वा उचितं पदं लिखन्तु। प्रश्नसङ्ख्या 7 पाठे प्रयुक्तानि अव्ययपदानि क्रियापदानि च चित्वा समुचिते स्थाने लिखन्तु। तालिकाद्वयं वर्तते। अव्ययानि इति प्रथमा तालिका। द्वितीया तालिकायां क्रियापदानि यथा कुत्र। अग्रे रिक्तस्थानानि सन्ति। क्रियापदानि यथा स्मरामि। अग्रे रिक्तस्थानानि सन्ति। प्रथमतालिकायाम् अव्ययपदानि पाठात् चित्वा लिखन्तु। द्वितीयतालिकायां च पाठात् चित्वा सर्वाणि क्रियापदानि लिखन्तु। प्रश्नसङ्ख्या 8 निम्नलिखितानां पदानां स्वरूपं सावधानं दृष्ट्वा उदाहरणानुसारं लिखन्तु। एकं चित्रमस्ति। चित्रे पर्वतः अस्ति। पर्वतात् नदी निस्सरति। एकः कृषकः अस्ति। सः नद्याः
रेणुम् अपाकरोति। वाक्यानि लिखितानि सन्ति यथा समुद्रस्य मध्ये। उत्तरमस्ति समुद्रमध्ये। एवं प्रकारेण अग्रे आत्मना लिखन्तु। रिक्तस्थानेषु क द्वीपानां समूहः रिक्तस्थानं। ख रामायणस्य काले रिक्तस्थानं। ग भारतस्य भूमिः रिक्तस्थानं। घ उद्योगस्य विषयः रिक्तस्थानं। ङ देशस्य भक्तः रिक्तस्थानं। च समुद्रस्य तलं रिक्तस्थानं। रिक्तस्थानेषु पदानि योजयित्वा शुद्धं पदं लिखन्तु। पृष्ठसङ्ख्या 25 योग्यताविस्तरः। एकं स्फोरकपत्रमस्ति। स्फोरकपत्रे लिखितमस्ति एकं श्रीविजयपुरं भारतीयसर्वकारेण पोर्ट ब्लेयर इत्यस्य नाम परिवर्त्य श्रीविजयपुरम् इति कृतम्। द्वितीयं स्कूबा डैविंग पृष्ठे प्राणवायोः कोशं स्थापयित्वा कोशे संलग्न नलिकया मुखनासिकाभ्यां श्वासग्रहणेन सह गभीरजले सन्तरणम्। तृतीयमस्ति स्नॉर्कलिंग उपनेत्रं धृत्वा समुद्रजलस्य उपरि प्लवनम्। चतुर्थमस्ति सिन्धुतलविहारः सी वॉक नाम्ना प्रसिद्धः। अस्मिन् गतिविधौ जनाः समुद्रस्य तलं यावत् गच्छन्ति। पञ्चमः कोरल रीफ प्रवालशैलसमूहः कोरल रीफ नाम्ना ज्ञायते। अत्र द्वीपानां पुरातननूतननामानि सन्ति यथा रॉस द्वीपः तस्य नूतनं नाम अस्ति नेताजी सुभाष चंद्र बोस द्वीपः। नीलद्वीपः एतस्य नाम परिवर्तितं शहीद द्वीपः। हैवलॉक द्वीपः इति स्वराजद्वीपः। अत्र अधोभागे चित्रमस्ति समुद्रस्य चित्रं। पर्वताः सन्ति, नारिकेलवृक्षाः अपि सन्ति। समुद्रे उर्मयः सन्ति। पृष्ठसङ्ख्या 26 अंडमान प्रशस्तिः। पेज संख्या 126। अंडमान प्रशस्तिः विभात्य वाच्यां बुधिगर्भसुभिः पुत्रः कनिष्ठः ननु भारतस्य सुनीलवारीश्रितस्निग्धगात्रः द्वीपेषु रम्यः द्वीपोण्डमानः राष्ट्रस्य गौरव अस्थानमितिहासे महत्स्थलम् असकृद्दर्शने योग्य मण्डमानो विराजते चण्डहिंसा स्वदेशार्थं द्रोहिणां खण्डनात् पुरा दण्डनैर्यत्तभुक्ता भू दण्डमानो विराजते हरितविपिनरम्यैः समृतो द्वीपवृन्दैः लसति परमवाच्यां नीलसिन्धोष्टतस्थः प्रथितभुवि निकोबार सेल्युलर लोकलोके प्रकृतिकृतिपरोऽयं राजते मेण्डमानः। परियोजना कार्यम् एकम् अंडमान इति क्षेत्रस्य विभिन्नानां स्थानानां तटानां च चित्राणि संगृह्य शीर्षकसहितं संग्रहपुस्तिकायां स्थापयन्तु। द्वितीयं भवान् भवती पितृभ्यां शिक्षकैः सह भ्रमणाय पर्वतप्रदेशे तटीयप्रदेशे च अगच्छत। तस्य एकेन परिच्छेदेन वर्णनं लिखन्तु। अत्र 11 अध्यायः समाप्तिं प्रति गच्छति। सद्यः भवन्तः शृण्वन्तः सप्तमी कक्षायाः संस्कृतध्वनिपाठ्यपुस्तकं दीपकं ध्वन्याङ्कनं वीरेन्द्र रावत वाचनस्वरः डॉ चंचल झा। डॉक्टर वाचस्पतिनाथ झा
मनिः। निर्माण सहयोगिनः कुसुमलता, निर्देशनं निर्माणं च विमलेश चौधरी, प्रस्तुतिः च CIET NCERT नवदेहली, भारतम्। सद्यः भवन्तः शृण्वन्तः सप्तमी कक्षायाः संस्कृतध्वनिपाठ्यपुस्तकं दीपकं, ध्वन्याङ्कनं वीरेन्द्र रावत, वाचनस्वरः डॉक्टर चंचल झा। निर्माण सहयोगिनः कुसुमलता, निर्देशनं निर्माणं च विमलेश चौधरी, प्रस्तुतिः च CIET NCERT नवदेहली, भारतम्।